शमी वृक्ष प्रार्थना। शमी शमयते पापं शमी शत्रुविनाशिनी अर्जुनस्य धनुर्धारी रामस्य प्रियदर्शिनी। शमीं कमलपत्राक्षीं शमीं कंटकधारिणीं आरोहतु शमीं लक्ष्मीं नृणामायुष्यवर्धनीं। नमो विश्वासवृक्षाय पार्थशस्त्रास्त्रधारिणे तत्त्वतः पत्रं प्रतीक्ष्यामि सदा मे विजयी भव। धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वश्च रैनं जहि रावणीम्। अमङ्गलानां प्रशमीं दुष्कृतस्य च नाशिनीं दुःस्वप्नहारिणीं धन्यां प्रपद्ये अहं शमीं शुभाम्। ओम शमी वृक्षाय नमः। शमी वृक्ष प्रार्थना। शमी शमयते पापं शमी शत्रुविनाशिनी अर्जुनस्य धनुर्धारी रामस्य प्रियदर्शिनी। शमीं कमलपत्राक्षीं शमीं कंटकधारिणीं आरोहतु शमीं लक्ष्मीं नृणामायुष्यवर्धनीं। नमो विश्वासवृक्षाय पार्थशस्त्रास्त्रधारिणे तत्त्वतः पत्रं प्रतीक्ष्यामि सदा मे विजयी भव। धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वश्च रैनं जहि रावणीम्। अमङ्गलानां प्रशमीं दुष्कृतस्य च नाशिनीं दुःस्वप्नहारिणीं धन्यां प्रपद्ये अहं शमीं शुभाम्। ओम शमी वृक्षाय नमः। शमी वृक्ष प्रार्थना। शमी शमयते पापं